ॐ श्री परमात्मने नमः। श्री परमात्मने नमः। अथ पंचमोऽध्यायः। अथ पंचमोऽध्यायः। कर्मसन्न्यासयोगः। कर्मसन्न्यासयोगः। अर्जुन उवाच। अर्जुन उवाच। ज्यायसि चेत् कर्मणस्ते। ज्यायसि चेत् कर्मणस्ते। मता बुद्धिर्जनार्दन। मता बुद्धिर्जनार्दन। तत्किं कर्मणि घोरे माम्। तत्किं कर्मणि घोरे माम् नियोजयसि केशव। नियोजयसि केशव। ज्यायसि चेत् कर्मणस्ते। मता बुद्धिर्जनार्दन। ज्यायसि चेत् कर्मणस्ते। मता बुद्धिर्जनार्दन। तत्किं कर्मणि घोरे माम् नियोजयसि केशव। तत्किं कर्मणि घोरे माम् नियोजयसि केशव। श्रीभगवानुवाच। श्रीभगवानुवाच। सन्न्यासः कर्मयोगश्च। सन्न्यासः कर्मयोगश्च। निःश्रेयसकरावुभौ। निःश्रेयसकरावुभौ। तयोस्तु कर्मसन्न्यासात्। तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। कर्मयोगो विशिष्यते। सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ। सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ। तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी। ज्ञेयः स नित्यसन्न्यासी। यो न द्वेष्टि न काङ्क्षति। यो न द्वेष्टि न काङ्क्षति। निर्द्वन्द्वो हि महाबाहो। निर्द्वन्द्वो हि महाबाहो। सुखं बन्धात् प्रमुच्यते। सुखं बन्धात् प्रमुच्यते। ज्ञेयः स नित्यसन्न्यासी। यो न द्वेष्टि न काङ्क्षति। ज्ञेयः स नित्यसन्न्यासी। यो न द्वेष्टि न काङ्क्षति। निर्द्वन्द्वो हि महाबाहो। सुखं बन्धात् प्रमुच्यते। निर्द्वन्द्वो हि महाबाहो। सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथक् बालाः। साङ्ख्ययोगौ पृथक् बालाः। प्रवदन्ति न पण्डिताः। प्रवदन्ति न पण्डिताः। एकमप्यास्थितः सम्यक्। एकमप्यास्थितः सम्यक्। उभयोर्विन्दते फलम्। उभयोर्विन्दते फलम्। साङ्ख्ययोगौ पृथक् बालाः। प्रवदन्ति न पण्डिताः।
सम्यक् उभयोर्विन्दते फलम् एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत् साङ्ख्यैः प्राप्यते स्थानम् यत् साङ्ख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति यः पश्यति स पश्यति यत् साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते यत् साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्मा योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति न चिरेणाधिगच्छति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते कुर्वन्नपि न लिप्यते योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् अश्नन् गच्छन् स्वपन् श्वसन् नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् पश्यन् शृण्वन् स्पृशन् जिघ्रन्
अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् वर्तन्त इति धारयन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन लिप्यते न स पापेन पद्मपत्रमिवाम्भसा पद्मपत्रमिवाम्भसा ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा लिप्यते न स पापेन पद्मपत्रमिवाम्भसा बाह्यस्पर्शेष्वसक्तात्मा बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते सुखमक्षयमश्नुते बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगाः ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः न तेषु रमते बुधः ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् प्राक्शरीरविमोक्षणात्
तथान्तर्ज्योतिरेव यः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम् स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति ब्रह्मभूतोऽधिगच्छति योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः योऽन्तः सुखोऽन्तरारामः तथा